लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं त्रिवत्साङ्गं कौसुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमस्तमस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षम् अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरिः ओम्। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः सम्भवो भावनो भक्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः महाभूतो महानिधिः कुमुदं कुन्दरं कुन्द पर्जन्यः पावनो निलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुभिश्चत्रुतापनः न्यगरोदुम्बरो स्वस्थः चाणूरान्द्रनिशोदनः सहस्राक्षी सप्तजिह्वा सप्तैधा सप्तवाहनः भारभृत्करितो योगी योगिनः सर्वकामदः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितसर्वसमो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियर्होर्हा प्रियकृत्प्रीतिवर्धनः विहाय सर्वज्योति सुरविर्भुतभुग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुकृतो नैकदोग्रजः अनिर्भिन्नः सुरावर्षी लोकाधिष्ठानमद्भुतः सनातनः कपिलः कपिरव्ययः